मित्राणि नमस्कारः। मणिका संस्कृत अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं 20 अभ्यासं पठामः। अस्य अभ्यासस्य अस्मिन् प्रथमे भागे वयं पत्रलेखनं कथं कर्तव्यम् इति पठिष्यामः। मित्राणि, लेखनकौशलविकासदृष्ट्या पत्रलेखनस्य विशिष्टं महत्त्वं भवति। भाषाविकासाय भाषायां च प्रावीण्यं प्राप्तुं पत्रलेखनस्य महती आवश्यकता अस्ति। पत्रं कथं लेखनीयम् इति वयं अधुना पठिष्यामः। पत्रलेखनात् पूर्वम् अस्माभिः केचन अंशाः मनसि स्थापनीयाः। प्रथमः अंशः अस्ति प्रारम्भे यस्मात् स्थानात् पत्रं लिख्यते तस्य स्थानस्य नाम अथवा सङ्केतः पृष्ठस्य उपरि दक्षिणतः लेखनीयः। यथा शृङ्गेरी, भारतीवीथि, 56, कर्णाटकम्। द्वितीयः अंशः अस्ति स्थाननामतः अधः दिनाङ्कः लेखनीयः। यथा 14 दिनाङ्कः, मे मासः, 15,200 वर्षम्। तृतीयः अंशः अस्ति सम्बोधनम् अथवा कुशलवार्ता। स्थाननाम्नः निर्देशं दत्त्वा यं प्रति पत्रं लिख्यते तस्य अथवा तस्याः सम्बोधनं क्रियते। पत्रलेखने विविधानि सम्बोधनानि भवन्ति। यथा ज्येष्ठानां सन्दर्भे लिङ्गानुसारं मान्ये, पूज्ये, आदरणीय, माननीय इत्यादीनां सम्बोधकपदानां प्रयोगः क्रियते। कनिष्ठानाम् अथवा मित्राणां कृते प्रिया, सौम्य, प्रियबन्धो, प्रियसखी इत्यादीनां सम्बोधकपदानां प्रयोगः क्रियते। पत्रे सम्बोधनलेखनार्थम् एकं विशिष्टस्थानं भवति। स्थानसङ्केतस्य वामतः किञ्चित् अधोभागे सम्बोधनपदं लिख्यते। यथा मान्ये, मातः। सम्बोधनानन्तरं किं कर्तव्यम्? सम्बोधनानन्तरं नमस्कारः अथवा आशीर्वादः लिख्यते। ज्येष्ठानां कृते नमस्कारः, प्रणामः, चरणवन्दनं, प्रणमामि, नमस्ते इति वचनानि लिख्यन्ते। कनिष्ठानां कृते आयुष्मती भव, यशस्वी भव, आयुष्मान् भव इति वचनानि लिख्यन्ते। सम्बोधनस्य अधः नमस्कारः अथवा आशीर्वादः लेखनीयः। यथा सादरं प्रणमामि। अग्रिमं सोपानं किं भवति इति चेत् अग्रे पत्रस्य प्रतिपाद्यः विषयः अर्थात् यं विषयं वयं लेखितुम् इच्छामः सः विषयः आवश्यकतानुसारं विस्तरेण लिख्यते। अत्र वाक्यानि सुस्पष्टानि, सरलानि च भवेयुः। अधुना प्रतिपाद्यविषयानन्तरं किं कर्तव्यम् इति पठामः।
एषः भागः समाप्तिः इति मन्यते। पत्रं समापयितुं केचन अंशाः मनसि स्थापनीयाः। सर्वान्ते पुनः नमस्कारः, धन्यवादः अथवा निवेदनं क्रियते। ततः परं भवदीयः, त्वदीयः, विश्वासी, भवतः पुत्री, भवतः मित्रम् इत्यादि पदानि लिख्यन्ते। तदनन्तरं यः अथवा या पत्रं लिखति सः अथवा सा स्वकीयं नाम लिखति अथवा हस्ताक्षरं करोति। वयं पत्रलेखनस्य सामान्यशैलीं पठितवन्तः। अधुना साक्षात् पत्रलेखनस्य आरम्भः क्रियते। अत्र एकं पत्रं लिखितम् अस्ति। कोऽपि बालकः सुरेशः स्वविद्यालयस्य वर्णनं कुर्वन् स्वमित्रं प्रति पत्रम् अलिखत्। पत्रं पूर्णं न अस्ति। अस्मिन् लिखिते पत्रे कानिचित् रिक्तस्थानानि सन्ति। पूरणीयानि च पदानि एकस्यां मञ्जूषायां सन्ति। मञ्जूषातः समुचितं पदं चित्वा भवन्तः रिक्तस्थानानि पूरयन्तु। पत्रम् एवम् अस्ति। 89-5 सोमविहारः, नवदिल्ली, 15 दिनाङ्कः, मे मासः, 14,2000 वर्षम्। पितुः स्थानान्तरणवशात् सकुटुम्बाः सकुशलं दिल्लीं प्राप्ताः। मया अत्र एकस्मिन् नवजीवनम् इति नाम्नि विद्यालये प्रवेशः लब्धः। अहं प्रवेशं प्राप्य अतीव प्रसन्नः। यद्यपि अत्र आङ्ग्लभाषामाध्यमेन शिक्षा प्रदीयते, तथापि संस्कृतपठनपाठनस्य व्यवस्था वर्तते। अस्मिन् विद्यालये प्राथमिकः, माध्यमिकः, वरिष्ठमाध्यमिकः च इति 3 विभागाः सन्ति। अस्य विद्यालयस्य प्रमुखाणि आकर्षणानि सन्ति विशालानि क्रीडाक्षेत्राणि, निर्मलजलोपेतं तरणतालं, विविधकलाकौशलप्रशिक्षणार्थं कार्यशालाः, विज्ञानप्रयोगशालाः, समृद्धाः सङ्गणकप्रयोगशालाः। विद्यालयम् उन्नताः वृक्षाः सन्ति। सहशिक्षाविद्यालयः। अत्र आचार्यः अतीव विनम्रः, परिश्रमी, सद्व्यवहारशीलः च अस्ति। शिक्षकाः शिक्षिकाः च अतीव सुयोग्याः च सन्ति। विद्यार्थिनः सुसभ्याः, अनुशासनप्रियाः, परिश्रमिणः च वर्तन्ते। प्रतिवर्षं 10-12 कक्ष्ययोः शिक्षापरिणामः 100% भवति। नान्यः विशेषः। स्वाध्यायविषये विस्तरेण पत्रं लिखतु। स्वगृहे सर्वेभ्यः मम वन्दनं निवेदयतु। तव अभिन्नं मित्रं। मञ्जूषायाम् एतानि पदानि सन्ति। प्रियमित्र रमेश, वयम् उत्तमा शिक्षणप्रवीणाः। एषः रामकृष्णपुरं सेक्टर् 2, सुरेशः। नमस्ते, अस्मि परितः। अधुना वयं पत्रस्य रिक्तस्थानानि
पूरयामः। वयं पूर्वमेव ज्ञातवन्तः यत् आरम्भे यस्मात् स्थानात् पत्रं लिखामः तस्य स्थानस्य नाम लिखामः। अतः मञ्जूषातः रामकृष्णपुरं सेक्टर् 2 इति स्थानसम्बद्धं पदं स्वीकृत्य रिक्तस्थानं पूरयामः। रामकृष्णपुरं सेक्टर् 2, 89, 5, सोमविहारः, नवदिल्ली, 15 दिनाङ्कः मे मासः 14/2000 वर्षम्। अग्रिमे रिक्तस्थाने सम्बोधनपदम् इति पूरणीयम्। अतः रिक्तस्थाने प्रियमित्रा रमेश इति सम्बोधनं पूरयामः। पत्रे सम्बोधनानन्तरं नमस्कारवचनं लिख्यते इति अस्माभिः आरम्भे एव ज्ञातम्। अतः नमस्ते इति पदेन अग्रिमं रिक्तस्थानं पूर्यते। पितुः स्थानान्तरणवशात् वयं सकुटुम्बाः सकुशलं दिल्लीं प्राप्ताः इति वाक्ये वयम् इति कर्तृपदं पूरयामः। अहं प्रवेशं प्राप्य भृशं प्रसन्नः इति वाक्ये उत्तमपुरुषस्य क्रियापदस्य आवश्यकता अस्ति। यतः वाक्ये अहम् इति उत्तमपुरुषस्य कर्ता अस्ति। अतः मञ्जूषातः अस्मि इति उत्तमपुरुषस्य क्रियापदेन रिक्तस्थानपूर्तिः क्रियते। अहं प्रवेशं प्राप्य भृशं प्रसन्नः अस्मि इति वाक्यं भवति। संस्कृतपठनपाठनस्य व्यवस्था वर्तते इति वाक्ये व्यवस्था इति विशेष्यपदम् अस्ति। एतस्य विशेष्यपदस्य कृते उत्तमा इति विशेषणपदं पूरयामः। अतः वाक्यं भविष्यति संस्कृतपठनपाठनस्य उत्तमा व्यवस्था वर्तते इति। विद्यालयं परितः उन्नताः वृक्षाः सन्ति इति वाक्ये परितः इति अव्ययपदेन रिक्तस्थानं पूरितम्। परितः इति अव्ययपदप्रयोगार्थं कः विशिष्टनियमः? परितः इति शब्दप्रयोगकारणात् अस्मिन् वाक्ये विद्यालयः इति पदे द्वितीया विभक्तिः अस्ति। अग्रे पत्रे सहशिक्षा विद्यालयः इति वाक्ये एषः इति सर्वनामपदेन रिक्तस्थानस्य पूर्तिः क्रियते। अत्र इदं सर्वनामपदं विशेषणरूपेण अस्ति। अतः वाक्यं भविष्यति एषः सहशिक्षा विद्यालयः। शिक्षकाः शिक्षिकाः च अतीव सुयोग्याः च सन्ति इति वाक्ये शिक्षकशिक्षिकाणां विशेषणरूपेण प्रयुक्तस्य शिक्षणप्रवीणाः इति पदस्य आवश्यकता अस्ति। अतः अत्र रिक्तस्थाने इदं पदं लिख्यते। वाक्यं भविष्यति शिक्षकाः शिक्षिकाः च अतीव सुयोग्याः शिक्षणप्रवीणाः च सन्ति। सर्वान्ते लेखकः स्वकीयं हस्ताक्षरं करोति अथवा नाम लिखति इति वयम् आरम्भे ज्ञातवन्तः। अतः मञ्जूषायाः पत्रलेखकस्य नाम सुरेशः इति चित्वा रिक्तस्थानस्य पूर्तिः क्रियते।
तव अभिन्नं मित्रं सुरेशः। अग्रे मङ्गला शुल्कक्षमार्थं प्रधानाचार्यां प्रति प्रार्थनापत्रं लिखति। प्रार्थनापत्रस्य स्वरूपं किञ्चित् भिन्नं भवति। सामान्यतः पत्रस्य आरम्भे सेवायां, प्रतिष्ठायाम् इत्यादीनि पदानि भवन्ति। अनन्तरं प्रधानाचार्यस्य अथवा प्रधानाचार्यायाः सम्बोधनं भवति। ततः परं विद्यालयस्य नाम भवति। अनन्तरं विषयस्य शीर्षकं भवति। विषयस्य शीर्षकं लिखित्वा पुनः पुरुषेभ्यः श्रीमन्, महोदय, मान्यवरा इति, महिलाभ्यः श्रीमति, महोदये, मान्ये इति शब्दैः सम्बोधनं कृत्वा विषयः विस्तारपूर्वकः लेखनीयः भवति। अन्यः क्रमः पूर्ववत् एव भवति। अधुना अधोलिखितं प्रार्थनापत्रं पठित्वा मञ्जूषातः च पदानि चित्वा रिक्तस्थानानि पूरयामः। प्रधानाचार्यमहोदये, रोजरीविद्यालयः, वडोदरा। विषयः निवेदनम् इति। सविनयं निवेदनम् अस्ति यत् भवत्याः विद्यालये नवमकक्ष्यायाः छात्रा अस्मि। पिता एकः लिपिकः अस्ति। तस्य मासिकं वेतनं 2000 रूप्यकमात्रमेव अस्ति। मम एकः भ्राता 8मकक्ष्यायां, भगिनी च 5मकक्ष्यायाम्। अस्माकं कुटुम्बस्य निर्वाहः अतीव काठिन्येन भवति। अहं कक्ष्यायां प्रतिवर्षं प्रथमं स्थानं प्राप्नोमि। अतः शुल्कक्षमापणार्थं प्रार्थये। आशासे अत्र भवती मम एतां प्रार्थनाम् अनुग्रहीष्यति। भवत्याः शिष्या। दिनाङ्कः 17 दिनाङ्कः मे मासः 14,2000 वर्षम्। मञ्जूषायाम् एतानि पदानि सन्ति। आज्ञापालिका, मान्ये, धन्यवादः, पठतः, स्वीकृत्य, मङ्गला, मम, अहं, प्रतिष्ठायां, शुल्कक्षमार्थम्। प्रतिष्ठायां प्रधानाचार्यमहोदये, रोजरीविद्यालयः, वडोदरा। विषयः शुल्कक्षमार्थं निवेदनम् इति। मान्ये, सविनयं निवेदनम् अस्ति यत् अहं भवत्याः विद्यालये नवमकक्ष्यायाः छात्रा अस्मि। मम पिता एकः लिपिकः अस्ति। तस्य मासिकं वेतनं 2000 रूप्यकमात्रमेव अस्ति। मम एकः भ्राता 8मकक्ष्यायां, भगिनी च 5मकक्ष्यायां पठतः। अस्माकं कुटुम्बस्य निर्वाहः अतीव काठिन्येन भवति। अहं कक्ष्यायां प्रतिवर्षं प्रथमं स्थानं प्राप्नोमि। अतः शुल्कक्षमापणार्थं प्रार्थये। आशासे अत्र भवती मम एतां प्रार्थनां स्वीकृत्य अनुग्रहीष्यति। धन्यवादः। भवत्याः आज्ञापालिका शिष्या, मङ्गला। दिनाङ्कः 17 दिनाङ्कः मे मासः 14,2000 वर्षम्।
रिक्तस्थानपूर्तिपूर्वं सम्पूर्णपत्रस्य मञ्जूषायां च प्रदत्तशब्दानाम् अथवा पदानां वाचनं सावधानतया एकदविवारं कर्तव्यम्। तत्पश्चात् निर्धारितव्यं यत् कस्मिन् रिक्तस्थाने कस्य पदस्य आवश्यकता अस्ति, यथा कर्तृपदस्य, क्रियापदस्य, विशेष्यपदस्य, विशेषणपदस्य, अव्ययस्य, सम्बोधनस्य, स्थाननाम्नः, पत्रलेखकस्य अथवा अन्यस्य कस्यचित् विशिष्टपदस्य। तदनुसारमेव उपयुक्तपदेन रिक्तस्थानपूर्तिः करणीया। 4 स्थानानि प्रति विशिष्टम् अवधानं ध्यातव्यम्। पत्रं कुतः लिख्यते, कम् अथवा कां प्रति लिख्यते, सम्बोधनं किं प्रयोक्तव्यम्, एवञ्च पत्रं केन कया वा लिख्यते। अधुना पर्वतीयस्थलस्य भ्रमणार्थं गतायाः रमायाः मातरं प्रति पत्रलेखनम्। 77 बादामी उद्यानं, जम्मूकाश्मीर राज्यम्, 18 दिनाङ्कः, मे मासः, 14,2000 वर्षम्। श्रद्धेये, सादरं, भवत्याः आशीर्वादैः परह्यः सर्वे जम्मूतः बस्यानेन सकुशलं समागताः। यथाश्रुतं श्रीनगरं नूनं वसुन्धरायां नन्दनमिव विभाति। जम्मूतः श्रीनगरस्य सम्पूर्णः मार्गः अतीव रमणीयः। ऊधमपुरतः ऊर्ध्वम् आरोहणं प्रारभते। मार्गे कुद् इति नामकं स्थानम् अतीव रम्यम्। तत्रत्यं च जलं पातुं दूरादपि जनाः आगच्छन्ति, स्वस्थाः च भवन्ति। ततः किञ्चित् दूरे एकः पत्नीटाप् नामकम् उच्चतमं शिखरस्थं पर्यटनस्थलं यात्रिजनान् आकर्षयतीव। श्रीनगरे अस्माकं वासः लाल् चौकस्य समीपे एकस्मिन् यात्रिनिवासे अस्ति। अत्र शालीमार्, चश्माशाही, निशात् बाग्, हारवन् नामधेयानि कृत्रिमनिर्झरसंवलितानि नानाकुसुमशबलानि च 4 उद्यानानि काश्मीरम् अपरं देवलोकं कुर्वन्ति। काश्मीरस्य मध्ये डल् लेक् विद्यते, यत्र जलपोतसमानाः गृहनौकाः पर्यटकेभ्यः गृहनिवासानन्दं यच्छन्ति। नवनववस्त्रैः सुसज्जिताः शिकारा इति नाम्न्यः लघुनौकाः नववधूसमानाः सन्ति, यत्र यात्रिणः जलविहारस्य आमोदम् अनुभवन्ति। उभयतः विशालानि विपणनकेन्द्राणि विद्यन्ते। चार्चिनार् नामकम् एकं कृत्रिमं पिक्निक् स्थलं डल्लेकस्य मध्ये वर्तते। समीपे एव नेहरू उद्यानम् अपि पर्यटकानां महत् आकर्षणकेन्द्रम्। दुर्गानाग् नामकात् आरभ्य 50 फुट् उपरि शङ्कराचार्यमन्दिरं काश्मीरं स्वयं गत्वा एव दर्शनीयम्। शेषं भ्रमणानन्तरं विस्तरेण लेखिष्ये। मे प्रणामाः कथनीयाः। भवत्याः स्नेहमयी पुत्री। अत्र मञ्जूषायाम् एतानि पदानि सन्ति। सर्वसुविधापूर्णाः,
पितृचरणयोः डल्लेकं निर्झरात् रमा वर्तते। श्रीनगरं मातृचरणे प्रणामाः वयम्। सप्तसप्ततिः बादामी उद्यानं श्रीनगरं जम्मूकाश्मीर राज्यम् 18 दिनाङ्कः मे मासः 14/2000 वर्षम्। श्रद्धेये मातृचरणी सादरं प्रणामाः। भवत्याः आशीर्वादैः परह्यः सर्वे वयं जम्मूतः बस्यानेन सकुशलं समागताः। यथाश्रुतं श्रीनगरं नूनं वसुन्धरायां नन्दनमिव विभाति। जम्मूतः श्रीनगरस्य सम्पूर्णः मार्गः अतीव रमणीयः। ऊधमपुरतः ऊर्ध्वम् आरोहणं प्रारभते। मार्गे कुद् इति नामकं स्थानम् अतीव रम्यं वर्तते। तत्रत्यं च जलं पातुं दूरादपि जनाः आगच्छन्ति, स्वस्थाः च भवन्ति। ततः किञ्चित् दूरे एकः पत्नीटाप् नामकम् उच्चतमं शिखरस्थं पर्यटनस्थलं यात्रिजनान् आकर्षयतीव। श्रीनगरे अस्माकं वासः लाल्चौकस्य समीपे एकस्मिन् यात्रिनिवासे अस्ति। अत्र शालीमार्, चश्माशाही, निशात् बाग्, हारवन् नामधेयानि कृत्रिमनिर्झरसंवलितानि नानाकुसुमशबलानि च 4 उद्यानानि काश्मीरम् अपरं देवलोकं कुर्वन्ति। काश्मीरस्य मध्ये डल् लेक् विद्यते, यत्र जलपोतसमानाः सर्वसुविधापूर्णाः गृहनौकाः पर्यटकेभ्यः गृहनिवासानन्दं यच्छन्ति। नवनववस्त्रैः सुसज्जिताः शिकारा इति नाम्न्यः लघुनौकाः नववधूसमानाः सन्ति, यत्र यात्रिणः जलविहारस्य आमोदम् अनुभवन्ति। डल्लेकम् उभयतः विशालानि विपणनकेन्द्राणि विद्यन्ते। चार्चिनार् नामकम् एकं कृत्रिमं पिक्निक् स्थलं डल्लेकस्य मध्ये वर्तते। समीपे एव नेहरू उद्यानम् अपि पर्यटकानां महत् आकर्षणकेन्द्रम्। दुर्गानाग् नामकात् निर्झरात् आरभ्य 50 फुट् उपरि शङ्कराचार्यमन्दिरं काश्मीरं स्वयं गत्वा एव दर्शनीयम्। शेषं भ्रमणानन्तरं विस्तरेण लेखिष्ये। पितृचरणयोः मे प्रणामाः कथनीयाः। भवत्याः स्नेहमयी पुत्री रमा। अधुना प्रकाशकं प्रति लिखितं निम्नलिखितं पत्रं पश्यन्तु। प्रतिष्ठायां श्रीमतां प्रबन्धकमहोदयानां श्री अक्षरप्रकाशन संस्था, महात्मा गान्धी मार्गः, मुम्बै। मान्याः, अहं नवमकक्ष्यायाः छात्रः अस्मि। भवद्भिः सद्यः प्रकाशितानि नवमकक्ष्यायाः पाठ्यपुस्तकानि मया पुस्तकालये दृष्टानि। तेषु अहं कानिचन क्रेतुम् इच्छामि। अधोलिखितानि पाठ्यपुस्तकानि VPP द्वारा शीघ्रं प्रेषणीयानि। सरलसंस्कृतव्याकरणं, रचनापद्धतिः, मणिका, निबन्धप्रकाशः, संस्कृत अभ्यासपुस्तिका। येभिः पुस्तकैः सह अन्यसन्दर्भग्रन्थसूची अपि यदि प्रेष्यते तर्हि आत्मानम् अनुगृहीतं मन्ये। स धन्यवादम्।
भवतां विश्वासपात्रं श्यामघोषः 370,100 नीलगिरिः अलकनन्दा दिल्ली 110019। एवं प्रकारेण पत्रलेखनस्य विषये अस्माभिः ज्ञातम्। इतः परं पत्रलेखनस्य सर्वान् नियमान् मनसि स्थापयित्वा स्वजीवने अपि पत्रलेखनस्य माध्यमेन विचाराणाम् आदानप्रदानम् अस्माभिः कर्तव्यम्। पत्राचारमाध्यमेन संस्कृतभाषायाः विकासार्थं योगदानं च दातव्यम्। एतावता 20 पाठस्य प्रथमः भागः अत्र समाप्तः भवति। अग्रिमे भागे पुनः मिलामः। धन्यवादः।